शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलस्पन्दितुमपि। अतस्त्वामाराध्यां हरिहरविरिञ्जादिभिरपि प्रणन्तुं स्तोतुं वा कथमकृतपुण्यप्रभवति। तनीयां सम्पांसुं तव चरणपङ्केरुहभवं विरिञ्जिः सञ्चिन्वन् विरचयति लोकानविकलम्। वहत्येनं शौरिः कथमपि सहस्रेण शिरसां हरः संक्षुद्यैनं भजति बसितोद्दूलनविधिम्। अविद्यानामन्तस्तिमिरमिहिरद्वीपनगरी जठानां चैतन्य स्तबकमकरन्दश्रुतिजरी दरिद्राणां चिन्तामणिगुणनिका जन्मजलदौ निमग्नानां दंष्ट्रा मुररिपुवराहस्य भवति। त्वदन्यपाणिभ्याम् अभयवरदो दैवतगणः त्वमेका नैवासि प्रकटितवराभीत्यभिनया। भयात्रातुं दातुं फलमपि च वाञ्छा समधिकं शरण्ये लोकानां तव हि चरणावेव निपुणौ। हरिस्त्वामाराध्य प्रणतजनसौभाग्यजननीं पुरा नारी भूत्वा पुररिपुमपि क्षोभमनयत्। स्मरोऽपि त्वां नत्वा रतिनयनलेह्येन वपुषा मुनीनामप्यन्तः प्रभवति हि मोहाय महताम्। धनुःपौष्पं मौर्वी मधुकरमयी पञ्चविशिखाः वसन्तः सामन्तो मलयमरुदायो धनरथः। तथाप्येकः सर्वं हिमगिरिसुते कामपि कृपाम् अपाङ्गाते लब्ध्वा जगदिदमनङ्गो विजयते। क्वणत्काञ्चीदामा करिकलभकुम्भस्तननता परिक्षीणा मध्ये परिणतशरच्चन्द्रवदना। धनुर्बाणान् पाशं श्रेणिमपि ददाना करतलैः पुरस्तादास्तां नः पुरमतितु आहो पुरुषिका। सुधासिन्धोर्मध्ये सुरविटपिवाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीं। महीं मूलाधारे कमपि मणिपूरे हुतवहं स्थितं स्वादिष्टानि हृदि मरुतमाकाशमुपरि। मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपतं सहस्रारे पद्मे सहरहसि पत्या विहरसे। सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ती पुनरपि रसाम्नाय महसः। अवाप्य स्वां भूमिं भुजगनिभम् अद्युष्टवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्ठे कुहरिणी। चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः 44 वसुदलकलाश्रत्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणा परिणताः। त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्रा कल्पन्ते कथमपि विरिञ्जि प्रभृतयः। यदालोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दुष्प्रापाम् अपि गिरिशसायुज्य पदवीम्। नरं वर्षीयांसं नयनविरसं नर्म सुजढं तवापाङ्गालोके पतितमनुधावन्ति शतशः। गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचया हठात्त्रुट्यत्काञ्च्यः विगलितदुकूला युवतयः। क्षितौ 56 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 32 मनसि च 64 ये मयूखा तेषामाप्युपरि तव पादाम्बुजयुगम्। शरज्योत्स्नाशुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राण स्फटिकगुटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणा फणितयः। कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं। विरिञ्जिप्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिवाग्भिः विदधति सतां रञ्जनममी। सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभित्वां सहजननि संचिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिः वाग्देवी वदनकमलामोदमधुरैः। तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्नां स्मरति यः भवन्त्यस्यत्र स्यात् वनहरिणशालीननयनाः सहोर्वश्यावश्या कति कति न गीर्वाणगणिकाः। मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधः हरार्धं ध्यायेद्यो हरमहिषि ते मन्मथकलां स सद्यः संक्षोभं नयति वनिता इत्यतिलघु त्रिलोकीमप्याशु भ्रमयति रवीन्दुस्तनयुगां। किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारसिरया। तटिल्लेखातन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामाप्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो ददति परमानन्दलहरीम्। भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम्। त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्याम् आनम्रं कुटिलशशिचूडालमकुटम्। जगत्सूते दाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन् एतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञाम् आलम्ब्य क्षणचलितयोः भ्रूलतिकयोः। त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो द्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत् मुकुलितकरोत्तंसमकुटाः। विरिञ्जिपञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ। जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्य क्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायस्तव भवतु यन्मे विलसितम्। सुधामप्यास्वाद्य प्रतिभयजरामृत्युहरिणीं विपद्यन्ते विश्वे विदिशतमखाद्यादिविशदः कराळं यच्छ्वेलं कबलितवतः कालकलना न शम्भो तन्मूलं तव जननि ताटङ्कमहिमा। किरीटं वैरिञ्चं परिहर पुरस्कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्बारिमुकुटं प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोत्तिग्विजयते। स्वदेहोद्भूताभिः गृणवियणिमाद्याभि अभितः निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः। किमाश्चर्यं तस्य त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम्। चतुष्षष्ट्या तन्त्रैः सकलमतिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिः प्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम्। शिवशक्तिः कामः क्षितिरतरविशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमीहृल्लेखाभिः त्रिसृवि अवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम्। स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्ता मणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः। शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम्। अतः शेषशेषी इति अयमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः। मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापत्त्वं भूमिः त्वयि परिणतायां न हि परं त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे। तवाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनाम् अविषये निरालोके लोके निवसति हि बालोकभुवने। विशुद्धौ ते शुद्ध स्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानव्यवसितां ययो कान्त्यायान्त्या शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति। समुत्मीलत्संवेत् कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापातष्टादशगुणितविद्यापरिणतिः यदा दत्ते। ते दोषात् गुणमखिलम् अद्य पय इव। तव स्वादिष्टाने हुतवहमदिष्टाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां। यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति। तटित्वन्तं शक्त्या तिमिरपरिपन्ति स्फुरणया स्फुरन्नानारत्ना वरणपरिणतेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम्। तवाधारे मूले सहसमयया लास्य परया नवात्मानं मन्ये नवरसमहाताण्डवनठम्। उभाभ्यामेताभ्याम् उदयविधिम् उद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननी मज्जगदिदम्।